नमस्कार मित्राणि, शुभसन्ध्या। OSSTT विंशतिचतुर्विंशतिवर्षस्य ये छात्राः सन्ति तेषां कृते एतत् सत्रम् अत्यन्तं महत्त्वपूर्णं भवति। सत्रेऽस्मिन् अस्माभिः चर्चा कृता विषयः भवति संस्कृतशिक्षणस्य उद्देश्यम् इति। वयं पूर्वं संस्कृतशिक्षणस्य महत्त्वम् इति विषये चर्चां कृतवन्तः। तत् सत्रं यदि भवन्तः न दृष्टवन्तः, उपरि ऐ बटन् मध्ये तस्य लिङ्क् वर्तते, गत्वा द्रष्टुम् अर्हन्ति। अद्य प्रथमान्वतेः कश्चन अंशः भवति संस्कृतशिक्षणस्य उद्देश्यं, तस्य विषये सम्प्रति चर्चां कुर्मः एव। तर्हि आरम्भं कुर्मः एव। भवन्तः यदि नवीनाः सन्ति, भवन्तः अस्माकं सोशियल् मीडिया सैट् फलो कुर्वन्तु, तथा भवन्तः बहुविधः विषयाः प्राप्तुं शक्नुवन्ति। यदि भवन्तः अस्माकम् इन्स्टा मध्ये फलो कुर्वन्ति, संस्कृतनियुक्तिसम्बन्धी बहवः सूचनाः तत्र वर्तन्ते, ततः भवन्तः तान् प्राप्तुं शक्नुवन्ति। टेलिग्राम् तः भवन्तः PDF आदिकं प्राप्तुं शक्नुवन्ति एव। तर्हि आरम्भं कुर्मः। प्रारम्भिकसमये तत्र संस्कृतशिक्षणस्य उद्देश्यम् इति पदमस्ति एव। अस्माकम् अन्वतेः अपि नाम अपि भवन्तः द्रष्टुम् अर्हन्ति। अत्र अहं किञ्चित् दर्शयामि अस्माकं संस्कृतशिक्षणस्य शिक्षादानपद्धतिमध्ये प्रथमबिन्दुः आगच्छति संस्कृतशिक्षणस्य सामान्यं महत्त्वं यत् चर्चा जाता, अनन्तरमस्ति उद्देश्यं। संस्कृतशिक्षणस्य उद्देश्यानां सम्पर्के सम्प्रति अस्माभिः चर्चा करणीया भवति एव। प्रारम्भिकसमये उद्देश्यम् इति शब्दस्य को अर्थः इति एकवारं वयं पश्यामः एव। उद्देश्यं यदि वयं शब्दं पश्यामः, अत्र उद्देश्यशब्दे उत् उपसर्गपूर्वकं दिस् धातोः कर्मणि ण्यत् प्रत्यये उद्देश्यम् इति शब्दस्य निष्पन्नः भवति। एतत् वयं सर्वे अपि जानीमः, व्याकरणदृष्ट्या एतत् अहं स्थापितवान्। अन्यथा तु कदाचित् परीक्षासु एव परीक्षासु इत्युक्ते साक्षात्कारमध्ये पृच्छति, अन्यत्र न पृच्छति एव। उद्देश्यम् इति शब्दस्य अर्थं किं भवति? उत् उपसर्गपूर्वकं दिस् धातुः कर्मणि यणत् प्रत्यये उद्देश्यम् इति शब्दः निष्पन्नः भवति। उद्देश्य इति शब्दस्य अर्थः किम् अस्ति? न दिशानिर्देशकरणम् इति। दिशानिर्देशकरणम् इति एव तत्र किं भवति? उद्देश्यं शब्दस्य अर्थं भवति। सरलभाषया वदति, दिशां दर्शयति, लक्ष्यं प्रति प्रेरयति। अर्थात् सः दिशां दर्शयति, केन मार्गेण गन्तव्यम् इति उद्देश्यं दर्शयति, पुनश्च लक्ष्यं प्रति अपि प्रेरयति। अग्रे अहम् उदाहरणद्वारा किञ्चित् एतस्य स्पष्टतां करोमि, पश्याम्येव। शिक्षणस्य उद्देश्य अन्तर्गते त्रयः मुख्यबिन्दवः भवन्ति एव। शिक्षण उद्देश्ये अस्माकं मुख्यबिन्दुः त्रयं भवति, यथा दिशा, व्यवस्थितपरिवर्तनं, पुनश्च क्रिया इति। दिशा, व्यवस्थितपरिवर्तनं, क्रिया इति किं वदति? न अतः उद्देश्यानां निर्धारणं विवेकमाध्यमेनैव करणीयं। संस्कृतशिक्षणस्य उद्देश्यानां निर्धारणसमये त्रयः ध्येयाः पक्षाः सन्ति। तत्तु अग्रे चर्चां कुर्मः। एतेषां त्रयाणां बिन्दूनां विषये किञ्चित् स्पष्टतां करोमि क्षणम्। उद्देश्य इति सम्पर्के आगच्छति। उद्देश्ये किं वदति अत्र? न त्रयः मुख्यबिन्दवः यथा सन्ति। प्रारम्भिकसमये यदि भवन्तः शिक्षकः भवितुम् इच्छन्ति, भवताम् उद्देश्यः किम् अस्ति? भवन्तः B.Ed किमर्थं कुर्वन्ति? OSSTT किमर्थं लिखन्ति? तस्य उद्देश्यं भवति किं? नाम तत्र उद्देश्यं भवतः किं भवति? न अहम् एकः संस्कृतशिक्षकः भवामि इति। स्पष्टं? तदर्थं किं भवन्तः कुर्वन्ति? +3 मध्ये अथवा PG मध्ये यदा संस्कृतं पठन्ति, तस्मिन् समये भवतां लक्ष्यं भवति एकं। किं लक्ष्यं भवति? न अहं संस्कृतशिक्षकः भवामि। तदर्थं दिशा अर्थात् मार्गः निश्चितः भवति। +3 अनन्तरं PG अनन्तरं भवन्तः किं कुर्वन्ति? B.Ed निमित्तं परीक्षायां लिखन्ति। सः प्रथममार्गः, स एकः मार्गः। शिक्षकः भवितुम् एकः दिशा भवति। प्रथममार्गः स्पष्टः, अनन्तरं व्यवस्थितपरिवर्तनं। संस्कृतशिक्षकः यदि भवन्तः भवितुम् इच्छन्ति, तदर्थं व्यवस्थितपरिवर्तनं नाम तत्र विषय अनुगुणम् अध्ययनम् अपि भवेत्। अतः भवन्तः शिक्षाशास्त्रीविभागे पठन्ति, शिक्षाशास्त्रविभागे भवन्तः प्रवेशं कुर्वन्ति। तत्रापि विविधेषु क्षेत्रेषु भवन्तः संस्कृतशिक्षणविषये ध्यानं प्रदानं कुर्वन्ति। OSSTT निमित्तं पठन्ति, व्यवस्था आवश्यकतानुगुणं परिवर्तनम् अपि कुर्वन्ति। अनन्तरं क्रिया अर्थात् कार्यं कुर्वन्ति। केवलं चिन्तयन्ति इति न, व्यवस्थितपरिवर्तनं नाम चिन्तनं तत्र आगच्छति। क्रिया इति शब्दस्य अर्थं किं भवति? तदनुगुणं कार्यं भवितव्यम्। अतः भवन्तः अग्रे किं कुर्वन्ति? तदनुगुणं तस्य व्यवस्थां कुर्वन्ति। OSSTT निमित्तं भवन्तः मम चैनल् तः पठन्ति, पुस्तकानि पठन्ति, अन्य वैकल्पिकविषयान् अपि पठन्ति। एतेन भवतः किं भवति? परिवर्तनं भवति एव। एतेन भवन्तः लक्ष्यं प्रति प्राप्नुवन्ति एव। अस्तु, अग्रे पश्यामः। अस्माकं किं भवति? त्रीणि लक्ष्याणि सन्ति। एकः अस्ति ज्ञानात्मकपक्षः, भावात्मकपक्षः, मनोगत्यात्मकपक्षः। एवं प्रकारेण अस्माकं त्रीणि किं भवति? शिक्षणस्य उद्देश्यानि भवन्ति। संस्कृतशिक्षणस्य ज्ञानात्मकपक्षः कः भवति अथवा ज्ञानात्मक उद्देश्यं किम् अस्ति? पञ्चतन्त्रहितोपदेशस्य प्रति आग्रहसृष्टिः। ज्ञानं कुत्र अस्ति?
लघुबालाः सन्ति, लघुबालानां कृते यदि भवन्तः पाठयितुं गच्छन्ति तर्हि तेषां कृते ज्ञानं कुत्र वर्तते? तेषां कृते ज्ञानं भवति पञ्चतन्त्रहितोपदेशे, एतेषु स्थानेषु तेषां कृते ज्ञानं भवति। अतः पञ्चतन्त्रहितोपदेशे यथा ते पठेयुः तदर्थम् अस्माकं प्रयासः भवेत् एव। अग्रे वदति, चाणक्यनीतिश्लोकः विदुरनीतिश्लोकान् उक्त्वा सामाजिकमूल्यबोधं जागृतकरणीयं। भवन्तः यदि चाणक्यनीतिः भवतु अथवा भर्तृहरेः नीतिशतकं भवतु अथवा विदुरस्य विदुरनीतिं भवतु, एतान् यदि नीतिशास्त्रं भवन्तः यदि अधीतवन्तः ते ततः अपि किं भवति, अस्माकं सामाजिकज्ञानम् अपि लभ्यते एव। समाजे कथं जीवनीयम् इत्यादि विषये अपि ततः ज्ञानम् अपि लभ्यते। अतः तदपि चाणक्यनीति विदुरनीति इत्यादि श्लोकान् अपि अस्माभिः पठनीयं भवति एव। तृतीयबिन्दुमध्ये वदति, नाम किं संस्कृतशिक्षणस्य अन्य एकं किं वदति न, कालिदासकवीनां काव्यनाटकानां सम्पर्के सामान्यज्ञानप्रदानं। ज्ञानम् इत्युक्ते सः केवलं हितोपदेशं पठेयुः इति लक्ष्यं न भवति, सः चाणक्यनीति विदुरनीति इत्यादि विषये पठतु इत्यपि तस्य लक्ष्यं नास्ति। इतोपि एकं तस्य तत्र लक्ष्यं भवति, तद्भवति कालिदाससदृशकवीनाम् अपि विषयान् पठेयुः, तदर्थमपि अस्माकं प्रयत्नः भवेत् एव। उदाहरणनिमित्तम् एकमहं विषयं वदामि। यथा भवन्तः +3 इदानीम् NEP आगतं, NEP मध्ये यद् नवीनशिक्षानीतिः अस्ति तत्र अपि एषः भवति, एकः विकल्पः भवति माइनर् इति, मेजर् माइनर् इति आगच्छति। इत्युक्ते यद् इलेक्टिव् पेपर् भवति, इलेक्टिव् पेपर् मध्ये ये संस्कृतविषयाः सन्ति तत्र किं किम् अस्ति अहं वदामि। हितोपदेशः अस्ति इलेक्टिव् मध्ये, इदानीं ये +3 मध्ये पठिष्यन्ति तेषां तत्र के विषयाः इत्युक्ते हितोपदेशः अर्थात् ज्ञानात्मकलक्ष्यं भवति। पुनश्च संस्कृतसाहित्यस्य इतिहासमिति, इत्युक्ते तत्र रामायणतः आरभ्य पूर्णरूपेण संक्षिप्तपरिचयः, एतेन किं भवति, ते संस्कृतं पठितुम् अग्रे आगच्छन्ति एव, तदेव भवति ज्ञानात्मकलक्ष्यम् इति। अनन्तरमस्ति भावात्मकलक्ष्यं। भावात्मकलक्ष्ये किं वदति न, छात्राणां संस्कृतभाषया सर्वाङ्गीनविकासाय प्रेरणाप्रदानं। ये छात्राः सन्ति ते इतोपि संस्कृतभाषया सर्वाङ्गीनविकासः भवेत् एव। अर्थात् एकम् उदाहरणं वदामि, एकः लज्जाकरविषयः भवति एव। एका संस्कृत अध्यापिका अस्ति, तमेव संस्कृतः अन्यस्थानस्य एकः संस्कृतशिक्षकः एव किं करोति, समस्यां कारयति। तत्र तस्य कारणं किं न, तस्य भावात्मकचिन्तनमेव तथैव अस्ति। अवगच्छन्ति इति चिन्तयामि। तत्र किं भवति न, छात्राणां संस्कृतभाषा सर्वाङ्गीनविकासः, अर्थात् वयं वदामः मातृवत् परदारेषु परद्रव्येषु लोष्ठवत् आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः। एकः तु स उपाधिं प्राप्तवान् पण्डितः इति, संस्कृतशिक्षकः विद्यालये पण्डितः इति एव परिचितः भवति। इदानीं सः पण्डितः इति परिचयं प्राप्नोति, किन्तु अन्यां कन्यां दृष्ट्वा यदि लालायितः भवति अथवा अन्यस्य द्रव्यं दृष्ट्वा यदि आत्मनः इति चिन्तयति, तं यदि द्रव्यं चोरयति, तस्य तु संस्कृतभाषा विकासः एव न भवति एव। अर्थात् छात्राणां संस्कृतभाषा सर्वाङ्गीणविकासाय अपि प्रेरणाप्रदानं। ते छात्राः यथा संस्कृतं यथा पठन्ति तथा शास्त्रम् आचरन्तु, तदर्थं प्रयत्नः भवेत्। साहित्य अनुराग उत्पादनं, संस्कृतसाहित्यक्षेत्रे अपि तेषाम् अनुरागवर्धनं भवेत् एव। रामायणं महाभारत आदि पाठयित्वा देशप्रेमभावना जागृतकरणीया। रामायणमध्ये भवन्तः पश्यन्तु तत्र किं विषयः अस्ति, कः विषयः भवति न, अत्यन्तः एव सरलः विषयः तत्र भवति। अपि स्वर्णमयी लङ्के न मे लक्ष्मण रोचते, जननी जन्मभूमिश्च स्वर्गादपि गरीयसी। अर्थात् यदि वयं समाजे पश्यामः इदानीं किं भवति, यदि अस्मभ्यं यदि कश्चन यदि सहस्ररूप्यकाणि ददाति तर्हि किञ्चित् वयम् अस्माकं किं भवति, लोभ आसक्तः भूत्वा वयं तद् धनं स्वीकुर्मः। किन्तु यदा रामचन्द्राय किं भवति, रामायणे स्वर्णेन निर्मितः लङ्का लभ्यते, तस्मिन् समये रामचन्द्रः लङ्कां त्यजति एव। स वदति लक्ष्मण जननी एव सर्वोत्कृष्टः अस्ति, तादृशभावना एव छात्राणां मनसि भवेत् एव। तदपि अस्माकं लक्ष्यं। तत् कुत्र आगच्छति न, भावना मध्ये परिवर्तनं भवेत् एव। यदा छात्रस्य भावना परिवर्तनं भवति, सः एव किं करोति, समाजकल्याणाय चिन्तयति। नीतिवाणी पुस्तकानां पठनाय उत्साहप्रदानं। नीतिवाणी पुस्तकानि यथा पठेयुः तदर्थमपि अस्माकं किं भवेत् न, प्रयत्नः भवेत् एव। काव्यनाटकादि पठित्वा रसानुभूतिप्राप्तिः, काव्यनाटक इत्यादि पठित्वा यथा रसानुभूतिप्राप्तिः भवेत् तदर्थमपि प्रयत्नः भवेत् एव। सर्जनात्मकशक्तेः अभिवृद्धेः साकं शास्त्रानुरागी यथा भविष्यन्ति। सर्जनात्मक इत्युक्ते रचनात्मकविषयाः पठित्वा पुनश्च तेन सह शास्त्र अनुरागी यथा भवेत् तदर्थमपि अस्माकं प्रयत्नः भवेत् एव। अग्रे अस्ति कौशलात्मक इत्युक्ते त्रयं भवति, ज्ञानात्मक, भावात्मक, कौशलात्मक। कौशलम् इत्युक्ते
अस्माकं कौशलानि सन्ति भाषाक्षेत्रे कौशलानि इत्युक्ते विविधानि कौशलानि सन्ति यथा भाषणकौशलं भवति क्रीडाकौशलं भवति मिथ्याकथनस्य कौशलं भवति कौशलानि विविधानि सन्ति भाषाक्षेत्रे कीदृशं कौशलं न भाषाक्षेत्रे कौशलद्वयं भाषणं लेखनम् इति कौशलद्वयं भवति तथैव वदति किं वदति न कौशलात्मकलक्ष्ये किं वदति न स्पष्ट उच्चारणेन सह स्वमनोभावं प्रकाशने दक्षता प्रदानम् इदानीम् अहं विविधेषु स्थानेषु साक्षात्कारनिमित्तं गतवान् एव तत्र मया दृष्टं केचन आगच्छन्ति तत्र यदा सः परिचयं पृच्छति सत्यं वदामि सः परिचयप्रारम्भिकसमये पृच्छति एव वयमपि पृच्छामः परिचयं किम् अस्ति वदतु ते अनन्तरम् ओडिया अथवा हिन्दी अथवा इङ्ग्लिश् भाषया परिचयं वदन्ति साक्षात्कार टीं मध्ये भवन्ति ते वदन्ति अरे संस्कृतशिक्षक भवन्तः भवितुम् आगच्छन्ति संस्कृतभाषया वदतु इति अनन्तरं ते किञ्चित् कुण्ठाम् अनुभवन्ति अवगच्छन्ति अर्थात् स्पष्ट उच्चारणेन सह स्वनाम स्वमनोभावप्रकाशने यथा दक्षता प्राप्तिः भवेत् अर्थात् अस्माकं भाषा वयं भाषा अध्यापकाः अस्माकमपि कौशलः एतादृशः भवेत् नाम येन केन प्रकारेण अस्माकं किं भवेत् परिचयद्वारा एव यः साक्षात्कारं स्वीकरोति सः अपि तथा स्यात् एव अग्रे अस्ति स्वरचितविषयं लेखनेन सह विषयहृदयङ्गमकरणं स्वयमपि एकं विषयमपि लिखियुः यथा तस्य रचना अपि तादृशी भवेत् पुनश्च विषयमपि हृदयङ्गमं कुर्युः एव पठितविषयम् आधृत्य सभाकार्येषु सक्रियता प्रदानं यत् पठितवान् तद् यथा व्यावहारिकज्ञानं भवेत् इति एव यथा भाषणकौशलमस्ति अतः सः गत्वा सभा इत्यादि कुत्रचित् अपि चालयितुं यथा समर्थः भवेयुः एव अस्तु शिक्षणस्य उद्देश्य सम्पर्के तानि तु त्रीणि लक्ष्याणि कुत्र आसन् इति संस्कृतशिक्षणस्य लक्ष्यम् इति तत्तु महत्त्वपूर्णं भवति एव तद् निश्चितरूपेण स्मरन्तु एतद् आवश्यकतास्थाने एतेषां स्क्रीन्शाट् भवन्तः स्वीकुर्वन्तु ज्ञानात्मक उद्देश्यम् एतस्य स्क्रीन्शाट् भवन्तः स्वीकुर्वन्तु आवश्यकता तु अत्यन्तं भवति अहम् अनन्तरं टेलिग्राम् मध्ये स्थापयामि यदि सम्भवति चेत् एतत् भावात्मकलक्ष्यमस्ति एतस्यापि स्क्रीन्शाट् स्वीकुर्वन्तु अग्रे एतत् कौशलात्मक एतस्यापि स्क्रीन्शाट् स्वीकुर्वन्तु एव अस्तु अत्यन्तं महत्त्वपूर्णविषयाः भवन्ति इदानीं गच्छामः अस्माकं शिक्षणस्य उद्देश्यानां सम्पर्के शिक्षणस्य उद्देश्यं त्रिविधं भवति एकं भवति ज्ञानात्मक भावात्मक क्षणमेकं ज्ञानात्मक भावात्मक पुनश्च अस्ति मनोगत्यात्मक इति एतत् कस्य मतं भवति न बेञ्जमिन् ब्लूम् महोदयस्य एतत् स्मरन्तु भवन्तः 1956 तमवर्षे कश्चन वैदेशिकः एव जर्मनी प्रदेशस्य एव एतत् मतं स्वकीयं मतं स्थापयति न केन एतत् शिक्षण उद्देश्य सम्पर्के कः स्वकीयं मतं स्थापयति इत्युक्ते सः भवति बेञ्जमिन् ब्लूम् इति एतस्मात् सन्दर्भात् 2023 मध्ये अहं पश्यामि बहवः यूट्यूब् मध्ये इदानीं पाठयन्ति किन्तु एतत् सत्रं न कोऽपि पाठयति वास्तविकं बेञ्जमिन् ब्लूम् महोदयस्य विषये शिक्षण उद्देश्य सम्पर्के अन्ये न वदन्ति यतोहि चिन्तयन्ति एतत् न आवश्यकम् इति न एतत् अत्यन्तं महत्त्वपूर्णं भवति यतोहि उद्देश्यानां सम्पर्के बेञ्जमिन् ब्लूम् महोदयः स्वकीयं मतं प्रारम्भिकसमये स्थापयति एव केचन अपि वदन्ति महोदय ओडियाभाषया अपि पाठयन्तु पश्यन्तु अस्माकं चेनल् नाम भवति संस्कृत मीडियम् अत्र माध्यमम् एव अस्माकं संस्कृतमस्ति अहमपि सरलसंस्कृतेन वदामि भवन्तः अपि प्रयत्नं कुर्वन्तु अवगन्तुं तथा कष्टं नास्ति एव प्रश्नः अपि संस्कृतभाषया एव आगच्छति एव अस्तु बेञ्जमिन् ब्लूम् महोदय एव किं भवति 1956 तमवर्षे एव शिक्षण उद्देश्यसम्पर्के एव स्वकीयं मतान् प्रकटयन्ति एव किं तत्र कति पक्षाः सन्ति तस्य मतानुसारं ज्ञानात्मकपक्षः भावात्मकपक्षः मनोगत्यात्मकपक्षः इति ज्ञानात्मकपक्षे किं भवति न ज्ञानात्मकपक्षे ब्लूम् महोदय लिखति ज्ञानात्मकशैक्षिक उद्देश्यानां वर्गीकरणम् इति शीर्षके ज्ञापितवान् यत् ज्ञानात्मक उद्देश्यैः ज्ञानात्मकपक्षस्य विकासे षड्वर्गाः सन्ति अत्र परिभाषां प्रति न गच्छन्तु ज्ञानात्मक इत्युक्ते छात्रस्य ज्ञानस्य वृद्धिनिमित्तं ज्ञानात्मकपक्षः अर्थात् ज्ञानस्य स्थायीकरणं यथा एकम् उदाहरणं वदामि भवन्तः यदा लघुबालाः आसन् तस्मिन् समये पणिक्य इति भवतां स्मरणे स्यात् एव 2 1 2 2 2 4 2 3 6 एतत् यः क्रमः आसीत् तद् इदानीं किमर्थं भवतां मन्ये इदानीमपि अस्ति किमर्थं सः विषयः पणिक्य इति विषयः इदानीमपि भवतां मनसि अस्ति इदानीमपि मस्तके अस्ति कारणं तस्य वयम् एतस्य सोपानस्य पालनं कृतवन्तः ज्ञानम् अस्माकं मस्तके स्थायीरूपेण किमर्थम् अस्ति तद्विषये सः वदति एव ज्ञानात्मकपक्षस्य 6 विभागाः सन्ति यथा एकं भवति ज्ञानं बोधः प्रयोगः विश्लेषणः संश्लेषणः मूल्याङ्कनम् इति अर्थात् ज्ञानतः मूल्याङ्कनपर्यन्तम् अस्माकं व्यवहारे पणिक्य आगता अतः अस्माकं मनसि एव पणिक्य इति भवति एव
यदि कश्चन पश्यति तर्हि एकवारं कामेण्ट् बाक्स् मध्ये वदतु पणिक्या यद् वयं बाल्यकाले अधीतवन्तः तस्य संस्कृतरूपं किं भवति इति। अस्तु पश्यामः। ज्ञानात्मकपक्षस्य षड् पक्षाः सन्ति, इत्युक्ते षड् सोपानानि सन्ति। प्रारम्भिकसमये ज्ञानं, यतोहि पणिक्या इति विषयः आगतः, अहं पणिक्याविषये वदामि। भवन्तः लघुबालाः आसन्, यदा तत्र गृहशिक्षां प्रति अथवा ट्यूशन् प्रति गतवन्तः, तत्र कश्चन स्यात् एव, यः उक्तवान् एतत् स्मरतु 2 1 2 2 2 4 पुस्तकं प्रदानं कुर्यात् अथवा लिखित्वा दद्यात्। भवन्तः दृष्टवन्तः, तद्भवति ज्ञानं। ज्ञानात् परं किम् अस्ति? बोधः। भवन्तः बोधितवन्तः, इत्युक्ते कदाचित् ते अपि उक्तवन्तः 2 1 2 अर्थात् एकः भवति चेत् सः तत्र द्वयम् इति भवति, द्वयमस्ति पुनश्च तेन सह इतोपि द्वयं मिलति चेत् तत्र किं भवति? 4 भवति। वयम् एतदेव स्मरितवन्तः। किम् एकं क्षणं किञ्चित् अहं लिखामि अत्र, भवतां स्मरणे यथा आगच्छेत्। 2 1 2 एतत् भवति एव, पुनश्च भवति 2 2 एतस्य क्रमः किञ्चित् विलोमः भवति एव। 2 2 4 2 3 6 एतत् अस्माभिः लिखितमेव, इत्युक्ते सः कदाचित् अस्मान् बोधयति एव। एकं द्वयम् अस्ति, इत्युक्ते ओडिया भाषा किञ्चित् वदामि, गोटे 2 अछि, गोटे 2 ताले 2 होउछि, 2टा 2 थिले 4, 2 रे 3टा 2 थिले 6, सेभଳି 2टा 4टा 2 थिले 8। एई क्रम अर्थात् एषः क्रम अस्माकं बोधने आगच्छति, अच्छा एवं प्रकारम् अस्ति इति। अनन्तरं किं कुर्मः? वयं तस्य पणिक्या इत्यस्य प्रयोगं कुर्मः। प्रयोगः कुत्र भवति? न तृतीयसोपाने वयम् एतस्य प्रयोगं कुत्र करणीयं? यदा वयं मिसाण इत्यस्य अस्माकं यदा मिसाण भवति तस्य स्थाने तस्य वयं प्रयोगं कृतवन्तः एव। एतेन कारणेन अस्माकं मनसि किञ्चित् एतद् अभवत् एव। अस्माकं परीक्षा भवति, टेस्ट् तस्मिन् समये अपि कृतवन्तः। विश्लेषणम् अग्रे, विश्लेषणम् अर्थात् किम्? अस्माकं कुत्र कुत्र दोषः भवति, अर्थात् कदाचित् अस्माकं मनसि पणिके इत्युक्ते तत्र अहम् इदानीं यदि अनुक्षणं कश्चन आगत्य पृच्छति 13 सप्ताह केते, तर्हि अस्माकं मुखस्य अनुक्षणम् उत्तरं न आगच्छति, कदाचित् बाल्यकाले स्यात् एव। तस्य वयं विश्लेषणं कृतवन्तः। विश्लेषणम् अर्थात् प्रारम्भिकसमये वयं दृष्टवन्तः अस्माकं यत्र यत्र अशुद्धः भवति तस्य मूल्याङ्कनं। विश्लेषणमिति शब्दस्य अर्थम् एवं भवन्तः अवगच्छन्तु, माने आपण जेतेबेले पणिक्या पढ़िथिले, पणिक्या पढ़िया समय कौन होइथिला ना छोट छोट जोड़ जोड़ी आपनकर भूल होउतिला, से भूल निजे ही तार समाधान करुथिले, से थिला आपनकर विश्लेषण। संश्लेषण कौन ना? संश्लेषणं भवति अन्य अपर व्यक्ति सहित यदि अस्माकं किं भवति ना संशोधनं भवति, अथवा भवन्तः दृष्टवन्तः स्यात् एव, माने जेतेबेले पणिक्या कहउथिले आउटे पिला किपरि पणिक्या कहउछि, आपनकर पणिक्या कहवा शैली किपरि, एई भଳି जेतेबेले आपण उभयଙ୍କ भितर आपण तुलना कले ताहा हिगला आपनकर संश्लेषण। अन्तिमे आगच्छति मूल्याङ्कनम्। इदानीं हम यदि पश्यामि किं भवति, भवन्तः कथम् इदानीं पणिक्या वदन्ति चेत् तस्य एका व्यवस्था भिन्ना भवेत्। इदानीं भवन्तः बहु क्षिप्रगत्या वक्तुं स्यात् एव, अतः वक्तुमपि समर्थः स्यात् एव, तद्भवति मूल्याङ्कनम्। एवं प्रकारेण बहूनि उदाहरणानि सन्ति, वयं तत्र चर्चां न कुर्मः, कदाचित् समयः भवति चेत् कुर्मः। तद् ज्ञानात्मकपक्षे षड् सोपानानि सन्ति: ज्ञानं, बोधः, प्रयोगः, विश्लेषणं, संश्लेषणं, मूल्याङ्कनम् इति एव। अग्रे अस्ति भावात्मकपक्षः इति। भावात्मकपक्षे सः किं वदति? भावात्मकपक्षे तथैव षड् सोपानानि सन्ति। भावात्मक इत्युक्ते अस्माकं मनसि सा भावना अपि भवेत् एव। भावात्मकपक्षे अभिवृत्ति, मूल्य, रुचि, प्रशंसा, सम्बन्ध, उद्देश्यानि सम्मिलितानि सन्ति। शिक्षकस्य कर्तव्यं इदं यत् सः भावात्मक उद्देश्येन छात्राणां भावात्मकपक्षस्य रुचीनां, संवेगानां, मनोवृत्तीनां, स्थायीभावनां च अधिकाधिक विकासः कुर्यात्। भावात्मकपक्षे शिक्षकस्य मुख्यं दायित्वं भवति। अर्थात् यदा वयं पाठयामः रामादिवत् भवितव्यं, न तु रावणादिवत्, ते रामस्य चरित्रमपि तथैव स्थापनीयमेव, येन तस्य मनसि रामचन्द्रः इति भावना आगच्छेत्। वयं यदि वदामः रामायणस्य उदाहरणं कथनसमये वयं यदि वदामः रामादिवत् भवितव्यं न तु रावणादिवत्, तस्मिन् समये रामस्य चरित्रमपि तथैव अस्माभिः उपस्थापनीयमेव, रावणस्य चरित्रमपि तथैव स्थापनीयमेव। स वदति किं न रुचि, केषुचित् विषयेषु संवेगः, मनोवृत्ति, स्थायीभाव, एतेषु विषयेषु अस्माकं ध्यानं दातव्यमेव। एतस्यापि षड्वर्गेषु विभाजनं भवति। एकः अस्ति ग्रहणम्, अनुक्रिया, सन्तोषः, अनुमूलनं, चिन्तनं, व्यवस्था इति। अग्रे अहम् एतस्य उदाहरणं स्थापयामि एव। भावात्मकपक्षेषु षड् उपायाः सन्ति एव: ग्रहणम्, अनुक्रिया, सन्तोषः, अनुमूलनं, चिन्तनं, व्यवस्था इति।
उदाहरणरूपेण अत्र वदामि। भवन्तः यदा अहं व्यक्तिगतरूपेण अहम् अवगच्छामि, विद्यालयक्षेत्रे अपि मम प्रायः 4 वर्षाणां कार्यः अभवत् एव। महाविद्यालये अपि इदानीं चलति कार्यं। तत्र विद्यालये यदा पाठयन् आसं तदा प्रारम्भिकसत्रेषु कक्षा न भवति। कदाचित् किं भवति, भोजनात् परम् अथवा भोजनस्य पूर्वम् इत्युक्ते कक्षा अत्यन्तं कष्टकरं भवति। भोजनात् पूर्वं तु अत्यन्तं कष्टकरं। तथापि अहं तेषु स्थानेषु तेषु स्थानेषु अहं पाठितवान्। छात्राः अपि साग्रहं पठितवन्तः। तस्य कारणं किं? तत्र भवति किं कारणं न, छात्राणां मनसि विषयस्य तथा स्थापनं भवेत्। तदर्थं किम् इत्युक्ते छात्रः यदि संस्कृतम् इति एकं शब्दं शृणोति, तस्य मनसि एका भावना आगच्छति, अरे संस्कृतमस्ति, सः बालको इति आगत्य पृच्छति। अतः अस्माकं किं भवेत्, तस्य मनसि उत्तमभावना एव निर्माणं करणीयः एव। यथा स विषयं श्रुत्वा च एषः शिक्षकः आगच्छति वा, अति उत्तममेव, अद्य पठनेन सह किञ्चित् क्रीडा भविष्यति, स्मार्ट् बोर्ड् इत्यस्य प्रयोगो भविष्यति। अनन्तरं विषयं सः शृणोति, च संस्कृतम् अस्माकं व्यवहारद्वारा सः प्रतिक्रियां दर्शयति। अग्रे वदति किं न, सन्तोषः, यदा सः विषयं शृणोति सः किं भवति, अच्छा एषः शिक्षकः आगच्छति, अहं सन्तोषः। अनन्तरं अनुगुणं परिवर्तनं करोति, चिन्तनं करोति, पुनश्च व्यवस्थां करोति। एतेषां विषये अधिकमपि अस्माभिः न चिन्ता करणीया। एतेषाम् अर्थमपि अस्माकं कदाचित् अधिकं व्याख्यां करोमि चेत् किं भवति, न समयस्य नाशः भवति एव। अनन्तरं कदाचित् एतेषु विषयेषु चर्चां कुर्मः एव। केवलम् एतत् स्मरन्तु, ग्रहणम्, अनुक्रिया, सन्तोषः, अनुमूलनं, चिन्तनं, व्यवस्था, एवं प्रकारेण अस्माकं किं भवति न, 6 पक्षाः सन्ति इति स्मरन्तु एव। तथैव मनोगत्यात्मकपक्षविषये यदि वयं पश्यामः, क्षणमेकं, सम्प्रति मनोगत्यात्मकपक्षे इति अस्ति, एतस्य विषये अपि अधिकम् अहं चर्चां न करोमि। केवलम् अत्र भवन्तः अपि सोपानानि स्मरन्तु, यतोहि अग्रे अपि प्रश्नाः अपि सन्ति, तेषां विषये अपि अस्माभिः चर्चा करणीया भवति। अधिकं कालं नाशं न कर्तुम् इच्छामि। कदाचित् व्यवस्था भवति चेत् स्व आरभ्य सत्रद्वयम्, इत्युक्ते प्रातः व्याख्यानात्मकसत्रं, पुनश्च सायङ्काले अभ्यासात्मकसत्रं, सत्रद्वयम् अहं स्थापयामि, येन भवतां किञ्चित् पठने सरलं भविष्यति। अग्रे अपि यतोहि अस्माकम् अस्ति एव ओडिया अपि सत्रम् आरम्भं कुर्मः, पुनश्च ओडिया अनन्तरं अस्माकम् अन्ये ये विषयाः सन्ति एव, यथा CDP मध्ये अपि किञ्चित् प्रवेशः भवेत् एव। चलतु, मनोगत्यात्मकपक्षे अपि किं भवति, मानसिकक्रियासु शारीरिकक्रियासु अधिकबलं ददाति। मनोगत्यात्मकपक्षे किं वदति, यद् अस्माकं गामिकक्रिया शारीरिकक्रियासु अधिकं बलं ददाति। अतः बेञ्जमिन् ब्लूम् महोदय एतदर्थं 6 वर्गाः एव स्थापयन्ति एव। किं वदति न, प्रारम्भिकसमये उद्दीपनं, द्वितीये कार्यकरणं, तृतीये नियन्त्रणं, चतुर्थे समयोजनं, पञ्चमे स्वाभाविकरणं, षष्ठवति स्वभावः इति। किन्तु सिम्पशन् पुनश्च किल्वर् एतयोः मतानुसारम् एतत् 5 भागेषु विभक्तः इति। के च तानि इत्युक्ते प्रत्यक्षीकरणं, व्यवस्था, निर्देशात्मक अनुक्रिया, कार्यप्रणाली, जटिलप्रत्यक्षक्रिया इति। कदाचित् अपि प्रश्नः एवं न आगच्छति कस्य मतानुसारम् इति, अतः केवलं पक्षाणां विषये स्मरणे स्थापयन्तु एव। प्रत्यक्षीकरणं, व्यवस्था, निर्देशात्मक अनुक्रिया, कार्यप्रणाली, पुनश्च जटिलप्रत्यक्ष अनुक्रिया, एवं प्रकारेण तत्र 5 वर्गाः इति भवन्तः स्मरणे स्थापयन्तु। कदाचित् समयः यदि लभ्यते चेत् एतेषां विषये अधिकं चर्चां कुर्मः एव। अस्तु, इदानीं केचन प्रश्नाः सन्ति, प्रश्नान् किञ्चित् वयं चर्चां कुर्मः एव। डेस् विना भाषाशिक्षायाः उद्देश्यं पूर्णं न भवति। कस्य विना अस्माकं लक्ष्यं पूर्णं न भवति, उद्देश्यं पूर्णं न भवति। इत्युक्ते अत्र भवति लक्ष्यं विना, यदि अस्माकं जीवने यदि लक्ष्यं नास्ति, अस्माकं जीवनम् अनुद्देश्यं भवति, उद्देश्यविहीनं भवति एव। अतः लक्ष्यं विना भाषाशिक्षा उद्देश्यं पूर्णं न भवति। परवर्ती प्रश्नः अस्ति, संस्कृतशिक्षणस्य उद्देश्यानां निर्धारणसमये 3 पक्षाः सन्ति। अधस्तनेषु कः न उपयुक्तः पक्षः? वयमपि जानीमः संस्कृतशिक्षणस्य यदि अस्माकं ये 3 उद्देश्यानि सन्ति, एकं भवति ज्ञानात्मकः, भावात्मकः, मनोगत्यात्मकः इति। तो एतेषु एव कः एकः पक्षः न भवति? ते उत्तरं भवति मनोवैज्ञानिकपक्षः इति। मनोवैज्ञानिकपक्षः अस्माकं न भवति एव। ये केपि पश्यन्ति कामेण्ट् बाक्स् मध्ये उत्तराणि लिखन्तु एव। अस्तु, अग्रे पश्यामः। शिक्षणस्य कति उद्देश्यानि सन्ति? शिक्षणस्य 3 उद्देश्यानि सन्ति। कानि च तानि इत्युक्ते क्षणमेकं, ज्ञानात्मकः, भावात्मकः, मनोगत्यात्मकः इति अस्माकं 3 भवन्ति। संस्कृतशिक्षणक्षेत्रे तत् किं भवति, कौशलात्मक इति भवति एव। एतत् स्मरन्तु एव। मनोस्थाने कौशल इति शब्दस्य प्रयोगः भवति एव।
ब्लूम महोदयानुसारं ज्ञानात्मकपक्षे कति सोपानानि सन्ति? ज्ञानात्मकपक्षस्य सोपानानां संख्या, तद् ज्ञानात्मकपक्षस्य सोपानानां संख्या भवति षड् इति। कदाचित् प्रश्नः अपि भवति एव कानि च तानि इति। तत् प्रारम्भिकसमये ज्ञानं, बोधः, प्रयोगः, पुनश्च विश्लेषणं, संश्लेषणं, मूल्याङ्कनम्, एवं प्रकारेण तानि षड् विभागेषु विभक्ताः सन्ति एव। पुनश्च इदानीम् इतः एव किञ्चित् सिचुवेशन् क्वश्चिन् भवति एव। प्रियङ्का लघुशिशूनां कृते सिंहशशककथां वदति। अनेन शिशूनां कस्मिन् क्षेत्रे विकासं भविष्यति इति तस्य किम् उद्देश्यम् अस्ति? एका प्रियङ्का इति एका शिक्षिका अस्ति, सा किं करोति एव सिंहशशककथाम् एव छात्राणां कृते वदति। तेन तस्य कस्य क्षेत्रे तस्य विकासः भविष्यति, छात्राणां कस्मिन् क्षेत्रे विकासः भविष्यति इति तस्य उद्देश्यं भवति। ज्ञानात्मक, भावात्मक, कौशलात्मक अथवा एबी च। अत्र सिंहशशककथा अस्माकं कुत्र आगच्छति? न सिंहशशककथा अस्माकम् आगच्छति हितोपदेश, पञ्चतन्त्र आदिषु। हितोपदेश, पञ्चतन्त्र इत्यादि विषयाः पाठनस्य अस्माकं लक्ष्यं किं भवति? न अस्माकं लक्ष्यं भवति न छात्राणां ज्ञानात्मकक्षेत्रे विकासः भवति। यतः सम्यक् उत्तरम् अत्र किं भवति? ज्ञानात्मक उद्देश्यम् इति। अग्रे अस्ति, माधवः कक्षारम्भे रामायणस्य उदाहरणानि ददाति। यथा रामादिवत् भवितव्यं न तु रावणादिवत्, अपि स्वर्णमयिलङ्के न मे लक्ष्मण रोचते, जननी जन्मभूमिश्च स्वर्गादपि गरीयसे, एतादृशानि उदाहरणानि स वदति एव। स कस्मिन् क्षेत्रे विकासाय प्रयत्नशीलः अस्ति? ज्ञानात्मक उद्देश्यं, भावात्मक उद्देश्यं, कौशलात्मक उद्देश्यं अथवा एबी च। सम्यक् विकल्पत्र किं भवति? भावात्मकलक्ष्यम् इति। भवन्तः उत्तराणि वदन्तु एव। तस्य किम् अस्ति? रामायणस्य प्रसङ्गः, महाभारतस्य प्रसङ्गः कुत्र आगच्छति? भावात्मकक्षेत्रे। तस्य भावनापरिवर्तनं भवेत् एव। अग्रे, अधोस्तनेषु किं भावात्मककौशलस्य अंशः नास्ति? भावात्मककौशलस्य अंशः न भवति। साहित्य अनुराग उत्पादनं, रामायणमहाभारतादि पाठयित्वा देशप्रेमभावना जागृता करणीया, नीतिवाणी पुस्तकानां पठनाय उत्साहप्रदानम् अथवा स्पष्ट उच्चारणेन सह स्वमनोभावं प्रकाशनाय दक्षता प्रदानं। वदामः अत्र सम्यक् विकल्पः किं भवेत् इति। अत्र सम्यक् विकल्पः किं भवति? अत्र अन्तिमविकल्पः, चतुर्थविकल्पः एव सम्यक् भवति। स्पष्ट उच्चारणेन सह स्वमनोभावं प्रकाशनाय दक्षता प्रदानम्। एतत् किं भवति? कौशलात्मकलक्ष्यस्य उदाहरणं भवति एव। परवर्ती प्रश्नः अस्ति, संस्कृतसाहित्यस्य कश्चन अंशः मिता सर्वदा कक्षायाम् उच्चारणे उच्चस्वरेण पठति, छात्रानपि पठनाय वदति। अनेन तस्य किम् उद्देश्यं भवति? ज्ञानात्मक, भावात्मक अथवा कौशलात्मक? सम्यक् उत्तरं किं भवति? कौशलात्मक। छात्राणां किं भवति? भाषणकौशलं, लेखनकौशलम् इत्यादि कौशलानां विकासे एव अस्माकं लक्ष्यं भवति। अत्र सम्यक् विकल्पः किं भवति? तत्र कौशलात्मक इति। अग्रे अपि प्रश्नाः सन्ति। कदा ब्लूम महोदय शैक्षिक उद्देश्यानां विषये स्वमतं दत्तवान्? तत् सम्यक् उत्तरं भवति 1956। क्षणमेकं। अग्रे, ज्ञानात्मकपक्षस्य सर्वोत्तमपक्षस्य नाम किं? तद् भवति मूल्याङ्कनम् इति। मूल्याङ्कनं यः सम्यक्तया करोति सः एव तस्य ज्ञानस्य कियत् अंशः सः अधीतवान्, कियत् अंशान् प्राप्तवान् इति सः अपि ज्ञातुम् अर्हति एव। मित्राणि, एतदेव अस्माकम् अद्यतनसत्रम् आसीत्, यत्र वयं प्रायः संस्कृतशिक्षणस्य उद्देश्यानां सम्पर्के चर्चां सम्यक् रूपेण कृतवन्तः। केषुचित् विषयेषु यदि भवतां संशयः अस्ति तर्हि भवन्तः तत् कामेण्ट् बाक्स् मध्ये वदन्तु। अन्यथा ये केपि एतावत् पर्यन्तम् अस्माकं सत्रं दृष्टवन्तः तेषां कृते एकवारं पुनः धन्यवादः। अग्रे पुनः मिलामः। तावत् पर्यन्तं विरमामि। शुभरात्रि। जयतु भारतं, वदतु संस्कृतं। वन्दे मातरं। धन्यवादः।